प्रति स्वागतम्। प्रधानवार्ताः। विमानपत्तनस्य नियमानुसारेण भविष्यति रेल स्थानकस्य सुरक्षा। 20 निमिषेभ्यः पूर्वमेव यात्रिकाः आगन्तव्याः। चीनदेशस्य राष्ट्रपतिना जिनपिंगेन चीनसेना युद्धसज्जतायै आदिष्टा। शिशुभ्यः दुबाईदेशः मार्गसुरक्षा शक्तीकृता। द्विदिनस्य राष्ट्रियकर्मण्यप्रतिषेधे जनाः कष्टम् अनुभूताः। स्वीयचित्रग्रहणावसरे निर्झर्यां पतित्वा विद्यार्थी मृतवान्। सम्प्रति वार्तायाः वार्ताप्रसारणस्य 96तमं सोपानं प्रति स्वागतम्। अयं शङ्करश्रीनिवासः भवन्तम् अभिवादये। वार्ताः विस्तरेण। विमानपत्तनस्य नियमानुसारेण भविष्यति रेल स्थानकस्य सुरक्षा। 20 निमिषेभ्यः पूर्वमेव यात्रिकाः आगन्तव्याः। रेल स्थानकस्य सुरक्षा विमानपत्तनस्य नियमानुसारेण सुदृढं भविष्यति इति योजना अस्ति। इत्यतः यात्रिकाः विशेषसुरक्षायाः कृते सुरक्षाबलानां विधारणं भविष्यति। एषा प्रक्रियायाः मध्ये रेल पर्यन्तं गमने विलम्बः न भवेत्। तदर्थं यात्रिकाः प्रायशः 20 निमिषेभ्यः पूर्वमेव रेल स्थानकं प्रति आगन्तव्याः। आरम्भे तु एषा व्यवस्था प्रयागस्य तथा कर्णाटकस्य हुब्बळ्ळि इति स्थानकयोः व्यवस्थिता। रेल प्रबन्धनेन 2200 स्थानकेषु एतादृशी सुरक्षायाः कृते योजना कृता। रेल स्थानकं पूर्णरूपेण प्रतिनिषिद्धं भविष्यति। स्थानकं प्रत्यागमनस्य सर्वान् मार्गान् चिह्नितं कृत्वा विधास्यति। सुरक्षा विधारणं विना अन्तःप्रवेशः न शक्यते। चीनदेशस्य राष्ट्रपतिना जिनपिंगेन चीनसेना युद्धसज्जतायै आदिष्टा। चीनदेशस्य राष्ट्रपतिना शी जिनपिंगेन सैन्यबलस्य परिवर्तनाय विषयेऽस्मिन् विशेषवार्तां कृतम्। शुक्रवासरे तेनोक्तं यत् निजपरिवर्तितवैश्विकसम्पत्कारणेन युद्धसज्जतायाः सर्वावश्यकता पूर्णतया करणीया इति। दक्षिणचीनसागरे अमेरिकीयसेनायाः हस्तक्षेपः तथा च ताइवानेन सह उद्भूते कार्यविषये चिन्ताम् अवर्धयत्। वार्ता एजेन्सी शिन्हु अनुसारेण जिनपिंगेन सेनायाः समक्षं वर्धितावरोधान्, सुरक्षायाः समस्याः तथा सैन्यनिवेशनस्य वर्धनाय चर्चा कृता। तेनोक्तं यत् सेनाः नवयुगाय रणनीतिविषये कार्यं करणीयम् तथा च युद्धस्य सज्जतायाः दायित्वमपि स्वीकरणीयम्। चीनदेशस्य सेंट्रल मिलिटरी कमीशन इत्यस्य अध्यक्षः अपि राष्ट्रपतिः जिनपिंग भवति। शिशुभ्यः दुबाईदेशः मार्गसुरक्षा शक्तीकृता। दुबाई मार्गगतागत आयोगेन मार्गसुरक्षाविधयः शक्तीकृताः। विद्यालययानान् विगणय्य यानचालनं कृतवतां दण्डशुल्केन सह यानचालनानुज्ञापत्रे दशश्यामबिन्दूनपि मुद्रणं करिष्यति। विद्यालययाने छात्राणाम् आरोहणावरोहणकाले स्थगनफलकं प्रकाश्यते। तस्मिन् समये पृष्ठतः आगन्तुकानि यानानि स्थगनीयानि। तदपि 5 मीटर् पूर्वं भवितव्यानि। नियमलङ्घकेभ्यः 1000 दिर्हं धनं दण्डं प्रदास्यते इति गतागतायोगस्य निरीक्षणाध्यक्षः मुहम्मद नब्हानः अवदत्। द्विदिनस्य राष्ट्रियकर्मण्यप्रतिषेधे जनाः कष्टमनुभूताः। विपक्षिदलानां द्विदिनस्य कर्मण्यप्रतिषेधे जनाः कष्टमनुभूताः। रेल रोड मार्गाः विपक्षिदलीयैः उपरोधिताः। केरले विपण्यः बलेन पिधातुं श्रमः आसीत् चेदपि वणिजः विपणि उद्घाटितवन्तः। दिल्ली, मुम्बै, चेन्नै, बंगळूरु, गुरुग्राम इत्येतेषु नगरेषु भङ्गं विना जनाः विचरन्ति। पूर्वोत्तरराज्येषु पश्चिमवङ्गे ओडिशायां च आक्रमणानि अभवन् इति आवेदनानि सन्ति। केन्द्रसर्वकारस्य कर्मकारविरुद्धप्रक्रमान् विरुध्य भवति अयं समरः। स्वीयचित्रग्रहणावसरे निर्झर्यां पतित्वा विद्यार्थी मृतवान्। कट्टक्देशीयः रोहनमिश्रः एतादृशं दारुणं मरणं प्राप्तवान्। ओडिशायाः भीमकुण्डनिर्झर्याः समीपे मयूरभञ्जे एव घटनेयं प्रवृत्ता। मित्रैः सह निर्झरीं प्राप्तः रोहनः स्वीयचित्रग्रहणावसरे स्खलितपादः नद्यामपतत्। अपघाते पतनस्य दृश्यानि समाजमाध्यमेषु प्रचरन्ति। प्रियमित्राणि, सम्प्रति वार्तायाः वार्ताप्रसारणस्य 96तमं सोपानम् अत्र सम्पूर्णतामेति।
विश्वे प्रप्रथमं भवति छात्राणां वार्ताप्रसारण कार्यक्रमः। ऐषमः अस्माकं मोदाय भवति। अधिकवार्तायै अस्माकं जालपुटं सन्दृश्यताम्। पुटसङ्केतः www.samprativarta.in। शुभं भूयात्।